क्या आपके जीवन में लगातार कठिनाइयाँ आ रही हैं? क्या आप हर प्रयास के बाद भी सफल नहीं हो पा रहे हैं? तो सुनिए और जपिए आज का अत्यंत प्रभावशाली गुरु मंत्र, जो जीवन के सभी विषम समयों में रक्षा करता है और प्रतिदिन जाप करने से मनचाहा फल प्रदान करता है। यह मंत्र न केवल दुर्लभ है बल्कि सिद्धि देने वाला है। अब शांत हो जाइए, आंखें बंद कीजिए और मन को स्थिर करके गुरुदेव की कृपा प्राप्त। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम प्रत्यहं तु पठेद्यो वै तस्य काम फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्ट प्रणाशनम। प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं। प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कां फलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं। प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। विषम अस्थस्तथा नृणां सर्वकष्टप्रणाशनं प्रत्यहं तु पठेद्यो वै तस्य कामफलप्रदम्। आपने अभी इस चमत्कारी मंत्र का 108 बार जाप किया। अब अपने जीवन में दिव्य ऊर्जा, गुरु कृपा और संतुलन का अनुभव करें। हर गुरुवार इस जाप को दोहराएं और अपना मनचाहा फल प्राप्त करें। अगर यह मंत्र आपके मन को छू गया हो तो वीडियो को शेयर करें, लाइक करें और ऐसे ही दिव्य साधनाओं के लिए चैनल दिव्य शक्तियाँ को जरूर सब्सक्राइब करें। कमेंट में लिखें ओम गुरुवे नमः ताकि गुरु की कृपा आपके जीवन में बनी रहे।